वंदे भारत मातरम मद भारत वंदे मातरम वंदे भारत मातरम मद भारत वंदे मातरम वंदे मातरम वंदे मातरम ಗೋಳಿಯಂ ವೀರವರಾಣ ಕಾಗಧನಾನಾಂ ವೀರಾಣ ಮಾತೃಭೂಮಯೇ ಲೋಕಹಿತಾಯ ಚ ನಿತ್ಯ ಸಮರ್ಪಿತ ಚಿತ್ತಾನ ಗೋಳಿಯಂ ವೀರವರಾಣ ಕಾಗಧನಾನಾಂ ವೀರಾಣ ಮಾತೃಭೂಮಯೇ ಲೋಕಹಿತಾಯ ಚ ನಿತ್ಯ ಸಮರ್ಪಿತ ಚಿತ್ತಾನಾಂ ಚಿತ್ತಕೋಪಾನಾಂ ಕೃತಕೃತ್ಯಾನಾಂ ಚಿತ್ತಕೋಪಾನಾಂ ಕೃತಕೃತ್ಯಾನಾಂ ಚಿತ್ತಂ ತೃಣವತ್ಕೃಷ್ಟಪತಾ ಮಾತೃಸೇವನಾದಾತ್ಮಜೀವನಿ ಸಾರ್ಥಕತಾಮಾನೀತವತಾ ವಂದೇ ಭಾರತ ಮಾತರಂ ಭಾರತ ವಂದೇ ಮಾತರಂ ವಂದೇ ಭಾರತ ಮಾತರಂ ವಚ ಭಾರತ ವಂದೇ ಮಾತರಂ नमो नमः सर्वेभ्यः अधुना सुभाषित संस्कृत संभाषण वर्ग अष्टादिने भवतः सर्वेभ्यः स्वागतं करोमि आई वेलकम ऑल ऑफ यू टू द एट्थ डे ऑफ सुभाषित संस्कृत कोर्स आई हैंड ओवर टू सुचित्रा जी फर्दर द टुडे सेशन सर्वेभ्यः नमस्ते सर्वे सम्यक् अभ्यासं कृत्वा आगतवन्तः इति चिन्तयामि गतदिनस्य किञ्चित् पुनस्मारणं कुर्मः अनन्तरम् अग्रे गच्छामः फलं वृक्षे अस्ति फलं वृक्षतः पतति वृक्षतः फलं पतति पर्णं वृक्षः पर्णं वृक्षतः पतति पुष्पं वृक्षः पुष्पं वृक्षतः पतति अंकनी हस्ततः पतति जलं चषकतः पतति चषकः चषकतः वृक्षः वृक्षतः पुस्तकं कपाटिका बालकः कपाटिकातः पुस्तकं स्वीकरोति बालकः कपाटिकातः पुस्तकं स्वीकरोति उत्पीठिका बालकः उत्पीठिकातः पुस्तकं स्वीकरोति जलं कूपीतः स्वीकरोति जलं नदीतः स्वीकरोति बालकः
विद्यालयतः गच्छति बालकः विद्यालयतः गृहं गच्छति बालकः ग्रंथालयः बालकः ग्रंथालयतः गच्छति बालकः आपणः बालकः आपणतः गच्छति बालकः वाटिका बालकः वाटिकातः गच्छति बालकः शाला बालकः शालातः गच्छति बालकः देहली बालकः देहलीतः गच्छति बालकः नदी बालकः नदीतः गच्छति बालकः गृहं बालकः गृहतः गच्छति बालकः मन्दिरं बालकः मन्दिरतः गच्छति पुत्रः अस्ति जनकः अस्ति पुत्रः जनकतः पुस्तकं स्वीकरोति पुत्रः जनकतः पुस्तकं स्वीकरोति जनकः पुत्रः जनकः पुत्रतः पुस्तकं स्वीकरोति जनकः सहोदरः जनकः अस्ति सहोदरः अस्ति पुस्तकं स्वीकरोति जनकः सहोदरतः पुस्तकं स्वीकरोति सहोदरः पुत्रः सहोदरः पुत्रतः पुस्तकं स्वीकरोति पुत्रः ज्येष्ठः पुत्रः ज्येष्ठतः पुस्तकं स्वीकरोति अनुजः अग्रजः अग्रजः अनुजः अनुजः अग्रजतः पुस्तकं स्वीकरोति अन्नपूर्णा भगिनी गायकः अध्यापकः गायकः अध्यापकतः पुस्तकं स्वीकरोति उत्तमम् अध्यापकः नर्तकः अध्यापकः नर्तकतः पुस्तकं स्वीकरोति सम्यक् नर्तकः चालकः नर्तकः चालकतः पुस्तकं स्वीकरोति सम्यक् उत्तमम् थैंक यू बबीता जी आम महोदय चालकः यन्त्रज्ञः चालकः यन्त्रज्ञतः पुस्तकं स्वीकरोति यन्त्रज्ञः नर्तकः नटः यन्त्रज्ञः नर्तकः पुस्तकं स्वीकरोति सम्यक् नटः वैद्यः नटः वैद्यतः पुस्तकं स्वीकरोति नटः वैद्यतः पुस्तकं स्वीकरोति सम्यक् वैद्यः चित्रकारः वैद्यः चित्रकारतः पुस्तकं स्वीकरोति सम्यक् चित्रकारः वृद्धः चित्रकारः वृद्धतः पुस्तकं स्वीकरोति वृद्धः सेवकः वृद्धः सेवकतः पुस्तकं स्वीकरोति सम्यक् उत्तमं भगिनि जनकः अस्ति महिला अस्ति जनकः महिलातः जलं स्वीकरोति जनकः महिलातः जलं स्वीकरोति महिला
ज्येष्ठा महिला ज्येष्ठातः जलं स्वीकरोति ज्येष्ठा अनुजा ज्येष्ठा अनुजातः जलं स्वीकरोति पुत्रः ज्येष्ठा पुत्रः ज्येष्ठातः जलं स्वीकरोति दीपा जी हरि ओम दीपा जी वाक्यं वदति वा हर्ष शर्मा हाँ दीपा जी हाँ नमस्ते नमस्ते वदतु महिला ज्येष्ठा महिला ज्येष्ठातः पुस्तकं स्वीकरोति सम्यक् ज्येष्ठा अनुजा ज्येष्ठा अनुजातः जलं स्वीकरोति हाँ अनुजा अग्रजा अनुजा अग्रजातः पुस्तकं स्वीकरोति अग्रजा कनिष्ठा अग्रजा कनिष्ठातः वस्त्रं स्वीकरोति सम्यक् गायिका अध्यापिका गायिका अध्यापिकातः पुस्तकं स्वीकरोति सम्यक् उत्तमं भगिनि धन्यवादः हर्ष शर्मा महोदय वाक्यानि वदति वा अध्यापिका चालिका अध्यापिका चालिकातः प्रश्नं पृच्छति अध्यापिका चालिकातः प्रश्नं पृच्छति अशुद्धं चालिकातः पुस्तकं स्वीकरोति चालिका चालिकां प्रश्नं पृच्छति चालिकातः पुस्तकं स्वीकरोति पुष्पं स्वीकरोति कंसं स्वीकरोति तालं स्वीकरोति छुरिकां स्वीकरोति मापिकां स्वीकरोति इन्द्रज्ञा वैद्या जयेष्टि हरि ओम कृति जी वैद्या वृद्धा वैद्या वृद्धातः स्यूतः स्वीकरोति स्यूतं स्वीकरोति वैद्या वृद्धातः स्यूतं स्वीकरोति वृद्धा महिला वृद्धा महिलातः पुष्पं स्वीकरोति सम्यक् महिला ज्येष्ठा महिला ज्येष्ठातः पुष्पं स्वीकरोति सम्यक् उत्तमम् जननी अस्ति सहोदरी अस्ति जननी सहोदरीतः लेखनीं स्वीकरोति सहोदरी पुत्रीतः खटीं स्वीकरोति पुत्री सखीतः कूपीं स्वीकरोति जननी सहोदरी महिला जननीतः लेखनीं स्वीकरोति महिला सहोदरीतः अङ्कनीं स्वीकरोति सहोदरी पुत्रीतः दर्वीं स्वीकरोति जननी जननीतः सहोदरी सहोदरीतः पुत्री पुत्रीतः माधवी जी मीनाक्षी जी नमो नमः जननी सहोदरीतः लेखनी स्वीकरोति सम्यक् लेखनीं स्वीकरोति उत्तमम् सहोदरी पुत्रीतः
अंकनी स्वीकरोति सम्यक् पुत्री सखीं सह घटी स्वीकरोति घटीं स्वीकरोति सखी अनुजः सखी अनुजः अनुजतः दूरवाणी स्वीकरोति दूरवाणीं स्वीकरोति सखी गायिका सखी सखी गायिकातः दर्वी स्वीकरो दर्वीं स्वीकरोति उत्तमं सम्यक् सम्यक् उत्तमम् राजा राम जी राजा राम महोदय वदति वा सखी नर्तकी सखी नर्तकी तः जलं स्वीकरोति सम्यक् उत्तमम् नर्तकी नटी नर्तकी नटी तः जलं स्वीकरोति नटी चित्रकारी नटी चित्रकारी तः पुस्तकं स्वीकरोति चित्रकारी मित्रं चित्रकारी मित्रं तः मित्रतः पुस्तकं स्वीकरोति सम्यक् चित्रकारी मित्रतः पुस्तकं स्वीकरोति चित्रकारी सखी चित्रकारी सखीतः पुनःपूरणीं स्वीकरोति उत्तमं चित्रकारी ज्येष्ठः चित्रकारी ज्येष्ठः ज्येष्ठतः ज्ञानं स्वीकरोति उत्तमं महोदय संतोष जोशी जी पुस्तक बालकः पुस्तकं स्वीकरोति बालकः स्यूतः बालकः पुस्तकं स्वीकरोति पुस्तकं उत्पीठिका पुस्तकं उत्पीठिकातः स्वीकरोति पुस्तकं कपाटिका बालकः पुस्तकं कपाटः स्वीकरोति सम्यक् उत्तमम् गृहं पुस्तकं गृहतः स्वीकरोति सम्यक् रविवासरः सोमवासरः मङ्गलवासरः बुधवासरः गुरुवासरः शुक्रवासरः शनिवासरः अद्य कः वासरः अद्य अद्य रविवासरः रविवासरः अद्य रविवासरः श्वः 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 सोमवासरः ह्यः यः शनिवासरः ह्यः शनिवासरः बालकः पठति बालकः लिखति बालकः खादति बालकः गच्छति बालकः क्रीडति बालकः तरति बालकः पठति बालकः अद्य अद्य पठति बालकः अद्य पठति क्रीडति बालकः अद्य क्रीडति बालकः तरति बालकः अद्य अद्य तरति बालकः चलति बालकः अद्य चलति बालकः पठति बालकः अद्य पठति
श्वः पठिष्यति बालकः अद्य पठति श्वः पठिष्यति बालकः क्रीडति बालकः क्रीडति बालकः श्वः क्रीडिष्यति बालकः श्वः क्रीडिष्यति बालकः तरति बालकः परश्वः तरिष्यति तरिष्यति बालकः चलति बालकः प्रपरश्वः चलिष्यति चलति चलिष्यति पठति पठिष्यति तरति तरिष्यति क्रीडति क्रीडिष्यति खादति खादिष्यति धावति धाविष्यति गच्छति गमिष्यति गच्छति गमिष्यति आगच्छति आगमिष्यति वदति वदिष्यति पठति पठिष्यति लिखति लेखिष्यति गच्छति गमिष्यति बालकः वदति हरि ओम स्क्रीन दृश्यते वा नास्ति महोदय शेयरिंग एतावत् पर्यन्तं न आगतं नैव महोदय वदति वदिष्यति सर्वे वदन्तु मौनं न कुर्वन्तु वदन्तु वदति वदिष्यति पठति पठिष्यति लिखति लेखिष्यति पाठयति पाठयिष्यति आगच्छति आगमिष्यति नमति नंस्यति नमति नंस्यति मिलति मेलिष्यति पृच्छति प्रक्ष्यति पृच्छति प्रक्ष्यति कथयति कथयिष्यति पिबति पास्यति खादति खादिष्यति गच्छति गमिष्यति क्रीडति क्रीडिष्यति तरति तरिष्यति बालकः वदति बालकः वदिष्यति बालकः श्वः वदिष्यति बालकः परश्वः वदिष्यति बालकः ऑगस्ट् मासे वदिष्यति बालकः बुधवासरे वदिष्यति भविष्यत् वदिष्यति बालकः पठति बालकः पठिष्यति बालकः लिखति बालकः लेखिष्यति रघुदेव महोदय वाक्यानि वदति वा वाक्यद्वयं वर्तमान भविष्यत् बालकः पठति बालकः पठिष्यति नमस्ते
बालकः श्वः पठिष्यति वाक्यद्वय बालकः पठति बालकः पठिष्यति बालकः पठति बालकः पठिष्यति बालिका लिखति बालिका लिखति बालिका लेखिष्यति सम्यक् पिता आगच्छति पिता आगमिष्यति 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 पिता आगमिष्यति सम्यक् उत्तमम् महिला खादति महिला खादिष्यति उत्तमं भगिनी सम्यक् धन्यवादः सरिता जी बालकः पिबति बालकः पास्यति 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 बालिका नमति बालिका नमस्यति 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 उत्तमम् बालकः लिखति बालकः लेखिष्यति उत्तमम् लिखति लेखिष्यति सम्यक् सस्मिता जी शीतल जी बालकः पिबति बालकः पिबष्यति बालकः पिबति बालकः पास्यति बालकः पास्यति रमेशः लिखति रमेशः लेखिष्यति सम्यक् उषा वदति उषा वदिष्यति उत्तमम् अग्रे वदतु सम्यक् उत्तमं भगिनि सम्यक् धन्यवादः शिवांगी जी बालकः गच्छति बालकः गमिष्यति बालकः वदति बालकः वदिष्यति बालिका लिखति बालिका लेखिष्यति जननी पिबति जननी पाठयति जननी पाठयति पुनः वदतु जननी पिबति जननी पाठयति पाठयति जननी पाठयति जननी सम्यक् सोहम जी बालक खादति बालक खादिष्यति खादिष्यति समय बालिका गच्छति बालिका गमिष्यति उत्तमम् बालिका क्रीडति बालिका क्रीडिष्यति सम्यक् छात्रः पृच्छति छात्रः पृच्छति उत्तमं सम्यक् बालकः गच्छति बालकः गमिष्यति बालकः पठति बालकः पठिष्यति बालकः पठति अहं पठामि बालकः गच्छति अहं गच्छामि बालकः लिखति अहं लिखामि बालकः पठति बालकः पठिष्यति अहं पठामि अहं पठिष्यामि अहं पठिष्यामि अहं क्रीडामि अहं क्रीडिष्यामि अहं खादामि अहं खादिष्यामि
अहम् चलामि अहम् चलिष्यामि अहम् धावामि अहम् धाविष्यामि अहम् पिबामि अहम् पास्यामि अहम् अद्य पठामि अहम् श्वः पठिष्यामि अहम् श्वः वदिष्यामि अहम् परश्वः आगमिष्यामि अहम् परश्वः प्रक्ष्यामि अहम् वदिष्यामि पठिष्यामि लेखिष्यामि गमिष्यामि वदिष्यामि बालकः पठिष्यति अहम् पठिष्यामि बालकः वदिष्यति अहम् वदिष्यामि बालकः लेखिष्यति अहम् लेखिष्यामि बालकः अध्यापकः पाठयिष्यति अहम् पाठयिष्यामि सानिया जी वाक्यद्वयम् ओ नमः नमो नमः बालकः पाठयिष्यति अहम् पाठयिष्यामि सम्यक् बालकः परश्वः तरिष्यति अहम् परश्वः तरिष्यामि उत्तमम् बालकः लेखिष्यति अहम् लेखिष्यामि सम्यक् उत्तमम् बालकः धन्यवादः वदतु बालकः प्रक्षति अहम् प्रक्ष्यामि उत्तमं महोदय सम्यक् शीतल जी वाक्यानि वदतु बालकः खादति बालकः अहं खादिष्यामि बालकः खादिष्यति अहं खादिष्यामि रमेशः लिखति अहं लेखिष्यामि रमेशः लेखिष्यति अहं लेखिष्यामि सम्यक् रमेशः पिबति अहं पास्यामि सम्यक् रमेशः पास्यति अहं पास्यामि उत्तमम् तन्मयी बालकः उत्तमं भगिनि सम्यक् धन्यवादः तन्मयी जी आं महोदय बालकः वदिष्यति आम् वदिष्यामि बालकः पाठिष्यति गायकः पाठिष्यामि गायकः पाठयिष्यति अहं पाठयिष्यामि गायकः पाठिष्यति अहं पाठयिष्यामि जनकः खादिष्यति अहं खादयिष्यामि सम्यक् अहं खादिष्यामि खादयिष्यामि न खादिष्यामि उत्तमं सम्यक् अन्नपूर्णा भगिनी बालकः मेलिष्यति अहं मेलिष्यामि उत्तमं बालकः क्रीडिष्यति अहं क्रीडिष्यामि सम्यक् रामः गमिष्यति अहं गमिष्यामि उत्तमम् अध्यापकः पाठयिष्यति अहं पाठयिष्यामि सम्यक् उत्तमं भगिनि वनिताजी बालकः वदति बालकः वदिष्यति अहं वदामि अहं वदिष्यामि बालकः पठति बालकः पठिष्यति अहं पठामि अहं पठिष्यामि उत्तमं धन्यवादः विशाल महोदय
बालकः तरिष्यति अहं तरिष्यामि बालकः गमिष्यति अहं गमिष्यामि बालकः क्रीडिष्यति अहं क्रीडिष्यामि बालकः खादिष्यति अहं खादिष्यामि सम्यक् उत्तमं महोदय सम्यक् बालकः पठति अहं पठामि बालकाः पठन्ति बालकः पठति बालकाः पठन्ति बालकः क्रीडति बालकाः क्रीडन्ति बालकः खादति बालकाः क्रीडन्ति बालकः पठिष्यति बालकाः पठिष्यन्ति बालकः खादिष्यति बालकाः खादिष्यन्ति बालिका पास्यति बालिकाः पास्यन्ति जननी चलिष्यति जनन्यः चलिष्यन्ति सहोदरी गास्यति सहोदर्यः गास्यन्ति पुरुषः पठिष्यति पुरुषाः पठिष्यन्ति महिला चलिष्यति महिलाः चलिष्यन्ति मित्रम् आगमिष्यति मित्राणि आगमिष्यन्ति गमिष्यति गमिष्यन्ति पठिष्यति पठिष्यन्ति तरिष्यति तरिष्यन्ति लेखिष्यति लेखिष्यन्ति पास्यति पास्यन्ति राजाराम जी बालकः वदिष्यति बालकाः वदिष्यन्ति बालिका पठिष्यति बालिकाः पठिष्यन्ति एव बालकः पादयिष्यति बालिकाः पादिष्यन्ति बालकः मेलिष्यति बालकाः मेलिष्यन्ति सम्यक् बालकः प्रक्षति बालकाः प्रक्षन्ति उत्तमं सम्यक् महोदय धन्यवादः मीनाक्षी भगिनी बालकः क्रीडिष्यति बालकाः क्रीडिष्यन्ति जननी कथयिष्यति जनन्यः कथयिष्यन्ति सम्यक् बालिकाः नमस्यति बालिकाः नमस्यन्ति बालिका नमस्यति बालिकाः नमस्यन्ति उत्तमं सम्यक् भगिनि महेश जी आं भगिनि वदति वा वाक्यद्वयं बालकः लेखिष्यति बालकाः लेखिष्यन्ति उत्तमं छात्रः नमस्यति छात्राः नमस्यन्ति गायकः मेलिष्यति गायकाः मेलिष्यन्ति सम्यक् उत्तमं भवान् पाठयति उत्तमं महोदय भवन्तः पाठयन्ति सम्यक् उत्तमं कृति जी बालकः क्रीडिष्यति बालकाः क्रीडिष्यन्ति
बालिका बालिका पाश्यति बालिकाः पाश्यन्ति पुत्री पुत्री लिखति लेखिष्यति पुत्र्यः पुत्र्यः पुत्री लेखिष्यति पुत्र्यः लेखिष्यन्ति उत्तमं मित्रं मित्रं गच्छस् गमिष्यति मित्राणि गमिष्यन्ति उत्तमं सम्यक् भगिनि उत्तमम् भास्कर जी भास्कर महोदय हर्षिणी जी बालिका पठिष्यति बालिकाः पठिष्यन्ति नर्तकी नर्तिष्यति नर्तिष्यति नर्तक्यः नर्तिष्यन्ति उत्तमम् जनकः नमिष्यति जनकाः नमिष्यन्ति नमस्यति नमस्यन्ति जनकः नमस्यति जनकाः नमस्यन्ति सम्यक् उत्तमं हरिहरन् जी मुखर्जी पुत्री गास्यति पुत्रः गास्यन्ति सम्यक् बालकः गच्छति गमिष्यति बालकः नमिष्यति बालकाः नमिष्यन्ति सम्यक् उत्तमम् धन्यवादः अहं पठिष्यामि अहं लेखिष्यामि अहं वदिष्यामि अहं धाविष्यामि अहं क्रीडिष्यामि अहं पठिष्यामि वयं पठिष्यामः वयं पठिष्यामः अहं पठामि वयं पठामः अहं पठिष्यामि वयं पठिष्यामः अहं लेखिष्यामि वयं लेखिष्यामः अहं गमिष्यामि वयं गमिष्यामः अहं गास्यामि वयं गास्यामः अहं संस्कृतं वदिष्यामि वयं संस्कृतं वदिष्यामः वदिष्यामि वदिष्यामः पठिष्यामि पठिष्यामः लेखिष्यामि लेखिष्यामः तरिष्यामि तरिष्यामः क्रीडिष्यामि क्रीडिष्यामः धाविष्यामि धाविष्यामः अहं चलिष्यामि वयं चलिष्यामः अहं चालयिष्यामि वयं चालयिष्यामः अहं पतिष्यामि वयं न पतिष्यामः अहं नेष्यामि वयं नेष्यामः अहं आनेष्यामि वयं आनेष्यामः अहं नर्तिष्यामि वयं नर्तिष्यामः अहं गास्यामि वयं गास्यामः शिवानी जी वाक्यद्वयं वदति वा
अहम् पठिष्यामि वयम् पठिष्यामः अहम् लेखिष्यामि वयम् लेखिष्यामः अहम् गमिष्यामि वयम् गमिष्यामः सम्यक् अहम् खादिष्यामि वयम् खादिष्यामः उत्तमम् अहम् क्रीडिष्यामि वयम् क्रीडिष्यामः सम्यक् उत्तमम् अहम् पठिष्यामि वयम् पठिष्यामः उत्तमं भगिनी सम्यक् नारायणन् महोदय कृपया वाक्यानि वदतु अहं क्रीडामि वयं क्रीडामः अहं खादामि वयं खादामः अहं क्रीडिष्यामि वयं क्रीडिष्यामः अहं क्रीडिष्यामि वयं क्रीडिष्यामः अहं चलिष्यामि वयं चलिष्यामि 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 अहं चलिष्यामि वयं चलिष्यामः अहं पास्यामि वयं पास्यामः सम्यक् उत्तमम् फणिश्री हरि ओं महोदय हरि ओं अहं नमस्यामि वयं नमस्यामः अहं मेलिष्यामि वयं मेलिष्यामः अहं पास्यामि वयं पास्यामः अहं खादिष्यामि वयं खादिष्यामः उत्तमम् भगिनि सम्यक् सोहं जी अहं चलिष्यामि वयं चलिष्यामः अहं खादिष्यामि वयं खादिष्यामः अहं चरिष्यामि वयं चरिष्यामः अहं सम्यक् उत्तमं महोदय धन्यवादः पठिष्यति पठिष्यन्ति पठिष्यामि पठिष्यामः वदिष्यति वदिष्यन्ति वदिष्यामि वदिष्यामः गमिष्यति गमिष्यन्ति गमिष्यामि गमिष्यामः गास्यामि गास्यति गास्यन्ति गास्यामि गास्यामः चलिष्यति चलिष्यन्ति चलिष्यामि चलिष्यामः मीनाक्षी भगिनी चतुष्टयं वाक्यचतुष्टयम् पठिष्यति अध्यापिका अध्यापिका पाठयति पाठयिष्यति अध्यापिका पाठयिष्यति अध्यापिका अध्यापिकाः पाठयिष्यन्ति अहं पाठयामि पाठयिष्यामि पाठयिष्यामि वयं पाठयिष्यामः उत्तमं सम्यक् मित्रं मित्रं मेलिष्यति मित्राणि मेलिष्यन्ति अहं मेलिष्यामि वयं मेलिष्यामः उत्तमं मित्रं मेलिष्यति मित्राणि मेलिष्यन्ति अहं मेलिष्यामि वयं मेलिष्यामः सम्यक् भगिनि उत्तमं पौर्णमीजी जननी कथयिष्यति जनन्यः कथयिष्यन्ति अहं कथयिष्यामि वयं कथयिष्यामः सम्यक् उत्तमम् बालकः बालकः लेखिष्यति बालकाः लेखिष्यन्ति अहं लेखिष्यामि वयं लेखिष्यामः सम्यक् बालकः लेखिष्यति बालकाः लेखिष्यन्ति
अहम् लेखिष्यामि वयम् लेखिष्यामः सम्यक् उत्तमम् सुरेश जी महोदय वाक्यानि वदति वा नमः बालकः नमस्यति बालकाः नमस्यन्ति अहम् नमस्यामि वयम् नमस्यामः नमस्यति नमस्यन्ति नमस्यामि नमस्यामः उत्तमम् क्रीडिष्यति बालकः क्रीडिष्यति बालकाः क्रीडिष्यन्ति अहं क्रीडिष्यामि वयं क्रीडिष्यामः उत्तमं महोदय सम्यक् मित्रः मेलिष्यति मित्राणि मित्रं मित्राणि मित्रं मेलिष्यति मित्राणि मेलिष्यन्ति अहं मेलिष्यामि वयं मेलिष्यामः सम्यक् उत्तमं सुरेशजी सम्यक् पठति पठन्ति पठामि पठामः पठिष्यति पठिष्यन्ति पठिष्यामि पठिष्यामः लिखति लिखन्ति लिखामि लिखामः लेखिष्यति लेखिष्यन्ति लेखिष्यामि लेखिष्यामः कृपया सर्वे गृहे अभ्यासं कुर्वन्तु अनेकानि वाक्यानि सम्यक् उत्तमम् अस्तु अश्वः अस्ति अश्वः अश्वः धावति अश्वः धावति अश्वः धावति कूर्मः अस्ति कूर्मः कूर्मः चलति कूर्मः चलति अश्वः धावति अश्वः शीघ्रं धावति अश्वः शीघ्रं धावति कूर्मः चलति कूर्मः मन्दं मन्दं चलति कूर्मः मन्दं चलति अश्वः शीघ्रं धावति कूर्मः मन्दं चलति हुसैन् बोल्ट् धावति हुसैन् बोल्ट् शीघ्रं धावति पीटी उषा धावति पीटी उषा शीघ्रं धावति पुरुषः कार्यानं चालयति पुरुषः शीघ्रं कार्यानं चालयति शीघ्रं पुत्रः धावति पुत्रः शीघ्रं धावति जननी धावति जननी मन्दं धावति पुरुषः कार्यानं चालयति पुरुषः शीघ्रं चालयति महिला मन्दं चालयति शीघ्रं मन्दम् अश्वः धावति अश्वः शीघ्रं धावति अश्वः शीघ्रं धावति कूर्मः मन्दं धावति पुरुषः चालयति पुरुषः शीघ्रं चालयति पुरुषः शीघ्रं चालयति शीघ्रं मन्दं सिंहः गर्जति सिंहः गर्जति सिंहः उच्चैः गर्जति सिंहः उच्चैः गर्जति मार्जारः रोदिति म्याव् म्याव् मार्जारः रोदिति मार्जारः शनैः रोदिति उच्चैः शनैः अध्यापिका शिक्षिका पाठयति शिक्षिका उच्चैः पाठयति छात्रा शनैः वदति शनैः पठति उच्चैः शनैः श्रेया घोषाल् गायति श्रेया मधुरं गायति श्रेया
मधुरं गायति सोनुनिगम गायति सोनुनिगम मधुरं गायति बालसुब्रह्मण्यः गायति बालसुब्रह्मण्यः मधुरं गायति जननी पचति जननी दोशां पचति अन्नं पचति जननी उत्तमं पचति जननी सम्यक् पचति बालकः पठति बालकः उच्चैः पठति बालकः उच्चैः पठति अश्वः धावति अश्वः शीघ्रं धावति अश्वः कथं धावति अश्वः कथं धावति अश्वः शीघ्रं धावति कूर्मः मन्दं चलति कूर्मः कथं चलति कूर्मः मन्दं चलति पुरुषः शीघ्रं चालयति पुरुषः कथं चालयति पुरुषः शीघ्रं चालयति बालकः धावति बालकः शीघ्रं धावति वृद्धः चलति वृद्धः कथं चलति वृद्धः मन्दं चलति मन्दं चलति सिंहः उच्चैः गर्जति सिंहः कथं गर्जति सिंहः उच्चैः गर्जति अध्यापिका उच्चैः पाठयति अध्यापिका कथं पाठयति उच्चैः पाठयति मार्जारः शनैः रोदिति छात्रः शनैः वदति जनकः उच्चैः भाषणं करोति महिला शनैः भाषणं करोति उच्चैः शनैः श्रेया घोषाल गायति श्रेया घोषाल कथं गायति श्रेया घोषाल मधुरं गायति अहम् उत्तरं वदामि प्रश्नं पृच्छतु अश्वः शीघ्रं धावति प्रश्नः अश्वः कथं धावति शीतलजी बालिका मधुरं गायति बालिका मधुरं गायति शीतलजी शिवांगी जी हाँ शीतल शीतलजी अश्वः शीघ्रं धावति अश्वः शीघ्रं धावति अश्वः कथं धावति अहम् उत्तरं वदामि प्रश्नं पृच्छतु बालिका मधुरं गायति बालिका कथं गायति शिवांगीजी पुत्रः उच्चैः पठति पुत्रः कथं पठति महिला शीघ्रं चलति महिला कथं चलति जनकः शीघ्रं जनकः कथं चालयति शुभा जी शुभा नमो नमः सम्यक् उत्तमं भगिनी वदति वा आम् वदामि श्रेया मधुरं गायति श्रेया कथं गायति पुत्रः शनैः वदति पुत्रः कथं वदति जननी सम्यक् पचति जननी कथं पचति कूर्मः मन्दं चलति कूर्मः कथं चलति सम्यक् उत्तमम् आरोग्यं सम्यक् अस्ति आरोग्यं कथम् अस्ति उत्तमं सम्यक् धन्यवादः
तन्मय जी आम महोदय अहम प्रश्नं पृच्छामि भवान उत्तरं वदतु आम अस्तु बालकः कथं पठति बालकः शनैः पठति बालकः शीघ्रं धावति बालकः कथं धावति बालकः शीघ्रं धावति जननी सम्यक् गायति जननी कथं गायति जननी कथं पचति जननी शीघ्रं पचति गायिका मधुरं गायति गायिका कथं गायति उत्तमं महोदय धन्यवादः कथं कथं एकवारं संख्या पठामः वयं षष्ठी पर्यन्तं पठितवन्तः अग्रे पठामः पञ्चदश आरभ्य अद्य पठामः पञ्चाशत् आरभ्य कुर्मः पञ्चाशत् सर्वे कृपया वदन्तु पञ्चाशत् एकपञ्चाशत् द्विपञ्चाशत् त्रिपञ्चाशत् चतुष्पञ्चाशत् पञ्चपञ्चाशत् षट्पञ्चाशत् सप्तपञ्चाशत् अष्टपञ्चाशत् नवपञ्चाशत् षष्ठिः एकषष्ठिः एकषष्ठिः द्विषष्ठिः त्रिषष्ठिः त्रिषष्ठिः चतुष्षष्ठिः चतुष्षष्ठिः पञ्चषष्ठिः पञ्चषष्ठिः षट्षष्ठिः षट्षष्ठिः सप्तषष्ठिः सप्तषष्ठिः अष्टषष्ठिः अष्टषष्ठिः नवषष्ठिः नवषष्ठिः सप्ततिः सप्ततिः एकसप्ततिः एकसप्ततिः द्विसप्ततिः द्विसप्ततिः त्रिसप्ततिः त्रिसप्ततिः चतुःसप्ततिः चतुःसप्ततिः पञ्चसप्ततिः पञ्चसप्ततिः षट्सप्ततिः षट्सप्ततिः सप्तसप्ततिः सप्तसप्ततिः अष्टसप्ततिः अष्टसप्ततिः नवसप्ततिः नवसप्ततिः अशीतिः अशीतिः एकाशीतिः द्वयशीतिः त्रयशीतिः चतुरशीतिः पञ्चाशीतिः षडशीतिः सप्ताशीतिः अष्टाशीतिः नवाशीतिः नवतिः एकनवतिः द्विनवतिः त्रिनवतिः चतुर्नवतिः पञ्चनवतिः षण्णवतिः सप्तनवतिः अष्टनवतिः
नवनवतिः शतम् शतम् अद्य सुभाषितं पठामः समये भोजनं निद्रा समये भोजनं निद्रा समये स्नानमाचरेत् व्यायामं समये कुर्यात् यमोभीतो गमिष्यति समये भोजनं निद्रा समये स्नानमाचरेत् व्यायामं समये कुर्यात् यमो भीतो गमिष्यति अर्थमस्ति समये भोजनं करणीयम् समये भोजनं कुर्मः रविवासरः अस्ति प्रातःकाले एकादशवादने उत्तिष्ठामः द्वादशवादने प्रातरसं खादामः एवं नास्ति समये भोजनं कुर्मः समये निद्रां कुर्मः समये स्नानं कुर्मः व्यायामम् अपि समये कुर्मः एवं कुर्मः चेत् यमस्य भीति न आवश्यकम् आरोग्यं सम्यक् भवति अतः यमो भीतो गमिष्यति यतस्य यमस्य भीतिः अपि न आवश्यकम् समये भोजनं निद्रा समये स्नानमाचरेत् व्यायामं समये कुर्यात् यमो भीतो गमिष्यति धन्यवादः सर्वे सम्यक् क्रियापदस्य अभ्यासं कुर्वन्तु वर्तमानकालस्य चत्वारि गच्छति गच्छन्ति गच्छामि गच्छामः गमिष्यति भविष्यत्कालं गमिष्यति गमिष्यन्ति गमिष्यामि गमिष्यामः अभ्यर्थना गच्छतु गच्छन्तु एकक्रियापदस्य दशरूपाणि गृहे सम्यक् अभ्यासं कुर्वन्तु श्वः पुनर्मिलामः प्रसिद्धजी धन्यवादः धन्यवाद सुचित्रा जी विक्रांत महोदय कृपया परीक्षा संबंधी सूचनायां वदतु I'd like to inform everyone that Vikrant ji would be briefing us about the exam related to this course so please pay attention yeah namo namaha am I audible aam mahodaya vadatu screen api drashtum shaknuvanti khalu sarve jana aam aam astu so just want to share some key dates with all of you today today as you see on the calendar up we are on 12th of July our next important date to note is 16th July which is going to be Thursday 16th July this live class that happens every day evening 6 p.m. that will end so on 16th July Suchitra Bhagini's last class will be there live after that on 18th July we will be conducting mock exam mock exam it will be only for trial I will tell more details about that in a little while from now so note that 18th July will be mock exam 19th July which is going to be Sunday that day will be the concluding session there will be a talk that will happen details about which will be announced so next Sunday will be samarop 20th July which is going to be Monday we will have our last webex practice session those 6 sessions that are going on in parallel for practice of the evening class that will continue even after 16th July when the live class ends so practice sessions will continue they will go until 20th July on 21st July which is going to be Tuesday we will roll out the questions for the level 1 exam So 21st July morning is what we are shooting for that you should have the questions
and 22nd by midnight you have to submit the answers again for both mock exam and the level 1 exam. I will give details in a little while again on the next slide. Note the next date, 26th July, which will be Sunday after next. It's also Kargil Vijay Divas. On that day, we will have level 1 results announced. And 27th July, the level 2, the next batch will start. So the level 2 classes will start. So here, just talking about the mock exam. Mock exam, the details about the mock exam will be announced after the 16th July last session from the live class, the Suchitra Bhagini's class. So that will be from 6 to 7. Post 7 o'clock, we will give more specific details about the mock exam. But just to note, it will happen on July 18th. And the exam is completely optional. But still, we strongly recommend all of you to attempt it so that you avoid any technical issues or otherwise for the last level 1 exam that is scheduled for 21st, 22nd of July. So again, we will not be circulating any results for the mock exam. It is optional exam, but do attempt so that if there are any glitches, we can solve that early on. Level 1 final exam will be July 21st, 22nd. Questions will be sent out by July 21st morning. Answers have to be submitted by July 22nd midnight, Indian Standard Time. So please note that by July 22nd midnight, you should submit your answers. Questions will be of three types. First, multiple choice questions will be there. The questions will be written. It will be in Devanagari and in English transliteration. You have to select the right answer and submit. Second type of questions will be where there will be an audio file that will be pointed to you. You have to listen to that audio file and then you have to pick the right answer from the choices that will be given. Final type of questions will be where the questions will be written and you will have to record your own audio and send the recording. And this is where the mock exam becomes very important, because if you are not familiar with how to do recording, how to share it and how to submit, this is where the mock exam will become useful to try that out. So please note again, mock exam on July 18th, final exams on July 21st and 22nd. And these are the key dates. Please take over. Okay, sure. Adhuna Shanti Mantra Vadami Sarve Kripaya Anuvadantu. Om Sarve Bhavantu Subhinaha Sukhinaha. Om Sarve Bhavantu Sukhinaha. Sarve Santu Niramaya. Sarve Santu Niramaya. Sarve Bhadrani Pashyantu. Sarve Bhadrani Pashyantu. Ma kaschit dukh bhagave. Ma kaschit dukh bhagave. Om Shanti Shanti Shanti. Om Shanti Shanti Shanti. All right. Punar Milamo. Yeah.